हाय हेलो नमस्ते प्रिय वीक्षकरे वेलकम टू सर्विस DIY डू इट योरसेल्फ नानु निम्म अच्चुमेच्चिन कन्नडति सावित्री सदावर्ती ನಿಮಗೆಲ್ಲ ವಾರಕ್ಕೆ ಒಂದು ಬಾರಿ ಭಗವದ್ಗೀತೆಯನ್ನ ನಾವು ನಮ್ಮ ಚಾನೆಲ್ ಅಲ್ಲಿ ಟೆಲಿಕಾಸ್ಟ್ ಮಾಡ್ತಾ ಇದೀವಿ. ಸೋ ಈಗ ನಾವು ಮುಂದಿನ ಅಧ್ಯಾಯಕ್ಕೆ ಹೋಗೋಣವಾ? ಹಾಗಾದ್ರೆ ವಾಣಿ ಮಹೇಶ್ ಅವರನ್ನ ನಮ್ಮ ವೇದಿಕೆಗೆ ಕರೆದುಬಿಟ್ಟು ನಮಗೆ ಮುಂದಿನ ಅಧ್ಯಾಯವನ್ನು ಕಲಿಸ್ಕೊಡಿ ಅಂತ ಕೇಳೋಣ. ಮೇಡಮ್ ಪ್ಲೀಸ್ ಬಂದ್ಬಿಟ್ಟು ನಮಗೆ ಮುಂದಿನ ಅಧ್ಯಾಯವನ್ನು ಕಲಿಸ್ಕೊಡಿ. ನಮಸ್ತೆ ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ನಾನು ಸವಿಸ್ DIY ಯೂಟ್ಯೂಬ್ ಚಾನೆಲ್ ಅಲ್ಲಿ ಭಗವದ್ಗೀತೆಯ 17ನೇ ಅಧ್ಯಾಯವನ್ನು ಹೇಳಿಕೊಡಲು ಬಂದಿದ್ದೇನೆ. ನನ್ನ ಜೊತೆಗೆ ಇದ್ದಾಳೆ ನನ್ನ ವಿದ್ಯಾರ್ಥಿನಿ ಇಬ್ಬನಿ. ನಮಸ್ತೆ. ಶ್ರೀಮದ್ಭಗವದ್ಗೀತೆ ಅಥ ಸಪ್ತದಶೋಧ್ಯಾಯ ಶ್ರದ್ಧಾತ್ರಯ ವಿಭಾಗ ಯೋಗ ಅರ್ಜುನೋವಾಚ ಯೇ ಶಾಸ್ತ್ರ ವಿಧಿ ಮೃತ್ಸೃಜ್ಯ ಯಜಂತೆ ಶ್ರದ್ಧಯಾನ್ವಿತಃ तेषां निष्ठातु का कृष्ण सत्वमाहो रजस्तमः श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्वानुरूप सर्वस्य श्रद्धा भवति भारत श्रद्धामयोयम् पुरुषः यो यच्छ्रद्धसः एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसः प्रेतान् भूतगणां चान्ये यजन्ते तामसा जनः अशास्त्राविहितं घोरम् तपन्ते एतपो जनः दम्भाहङ्कारसंयुक्तः कामरागबलान्वितः कर्षयन्तःशरीरस्थम् भूतग्राममचेतसः मां चैवान्तः शरीरस्थम् तान् विद्यासुर निश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानम् तेषां वेदमिमं शृणु आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनः रस्य सिद्धस्थिरावृद्ध्यः आहारसात्विकप्रियः कट्वं ललवणातुष्णा तीक्ष्णरुक्षविदाहिनः आहारराजसे श्रेष्ठः दुःखशोकमयप्रदः याता या मम गतरसम् पूतिपर्युषितं चयत् उच्छिष्टामपि चामेद्यम् भोजनम् तामसप्रियम् अपलाकाङ्क्षि विर्यज्ञः विदिदृष्टोऽयम्
विधि दृष्टोऽयम् इज्जते इज्जते यस्तव्य यस्तव्य मेवेति मनः मेवेति मनः समाधाय स समाधाय स सात्विकः सात्विकः अभिसन्धाय अभिसन्धाय तूपलम् तूपलम् दम्बार्त दम्बार्त मपि चैवयत् मपि चैवयत् इज्जते भरत श्रेष्ठ इज्जते भरत श्रेष्ठ तम् यज्ञम् तम् यज्ञम् विद्धिराजसम् विद्धिराजसम् विधिहीनम् विधिहीनम् सृष्टानम् सृष्टानम् मन्त्रहीनम् मन्त्रहीनम् मदक्षिणम् मदक्षिणम् श्रद्धाविरहितम् श्रद्धाविहरितम् यज्ञम् यज्ञम् तामसम् तामसम् परिचक्षते परिचक्षते देवद्विजगुरु देवद्विजगुरु प्राज्ञा प्राज्ञा पूजनम् पूजनम् शौचमार्जवम् शौचमार्जवम् ब्रह्मचर्य ब्रह्मचर्य महिंसा च महिंसा च शारीरम् शारीरम् तप उच्यते तप उच्यते अनुद्वेगकरम् अनुद्वेगकरम् वाक्यम् वाक्यम् सत्यम् प्रिय हितम् चयत् सत्यम् प्रिय हितम् चयत् स्वाध्याय स्वाध्याय व्यसनम् चैव व्यसनम् चैव वाग्मयम् वाग्मयम् तप उच्यते तप उच्यते मनःप्रसाद मनःप्रसाद सौम्यत्वम् सौम्यत्वम् मौनमात्मा मौनमात्मा विनिग्रह विनिग्रह भावसंशुद्धि भावसंशुद्धि रित्तेतत् रित्तेतत् तपोमानस तपोमानस मुच्यते मुच्यते श्रद्धया श्रद्धया परया तप्तम् परया तप्तम् तपस्त तपस्त त्रिविधम् नरै त्रिविधम् नरै अपलाकांक्षि अपलाकांक्षि विर्युक्तै विर्युक्तै सात्विकम् सात्विकम् परिचक्षते परिचक्षते सत्कारमान सत्कारमान पूजार्थम् पूजार्थम् तपोदम्बेन तपोदम्बेन चैवयत् चैवयत् क्रियते तदिह प्रोक्तम् क्रियते तदिह प्रोक्तम् राजसम् राजसम् चलमध्रुवम् चलमध्रुवम् मूढग्राहेणात्मनोयत् मूढग्राहेणात्मनोयत् पीडया क्रियते तपः पीडया क्रियते तपः परशोत्स परशोच धनार्थम् वा धनार्थम् वा तत्ताम तत्ताम समुदाहृतम् समुदाहृतम् दातव्य दातव्य मिति यद्धानम् मिति यद्धानम् दीयते नोपकारिणे दीयते नोपकारिणि देशे काले च पात्रे च देशे काले च पात्रे च तद्धानम् सात्विकम् स्मृतम् तद्धानम् सात्विकम् श्रुतम् यत्युप्रत्युप यत्युप्रत्युपकारार्थम् कारार्थम् फलमुद्दिश्य फलमुद्दिश्य वा पुनः वा पुनः दीयते च दीयते च परिक्लिष्टम् परिक्लिष्टम् तद्धानम् तद्दानम् राजसंस्मृतम् राजसंस्मृतम् आदेशकाले आदेशकाले यद्धानम् यद्धानम् अपात्रे वेच्च अपात्रे वेच्च धीयते धीयते असत्कृतम् असत्कृतम् मवज्ञातम् मतवज्ञातम् मवज्ञातम् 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 तत्ताम तत्ताम समुदाहृतम् समुदाहृतम् ॐ तत्सदिति निर्देशः ॐ तत्सदिति निर्देशः ब्रह्मण्यस्त्र ब्रह्मण्यस्त्र विधस्मृतः विधस्मृतः ब्रह्मण्णास्तेन ब्रह्मण्णास्तेन वेदाश्च वेदाश्च यज्ञाश्च यज्ञाश्च विहिता पुरः विहिता पुरः तस्माद्यो तस्माद्यो मृत्युदावृत्या मृत्युदावृत्या यज्ञदाना यज्ञदाना तपक्रियः तपक्रियः प्रवर्तन्ते प्रवर्तन्ते विधानोक्तः विधानोक्तः सततम् सततम् ब्रह्मवादिनाम् ब्रह्मवादिनम् तदत्तिन्य तदत्तिन्य तदत्तैन्यवि
तदत्तैनाभि संधाया संधाया फलं यज्ञं फलं यज्ञं तपक्रियः तपक्रियः दानक्रियाश्च दानक्रियाश्च विविधाः विविधाः क्रियन्ते क्रियन्ते मोक्षकांक्षिभिः मोक्षकांक्षिभिः सद्भावे साधुभावे च सद्भावे साधुभावे च सदित्येतत् सदित्येतत् प्रयज्यते प्रयज्यते प्रशस्ते प्रशस्ते कर्मणि तथा कर्मणि तथा सशब्द सशब्द पार्थयुज्यते पार्थयुज्यते यज्ञे तपसि यज्ञे तपसि दाने च स्थिति सदति चुच्यते चुच्यते कर्म चैव तदीर्तियम् तदीर्तियम् सदित्येव सदित्येव विधीयते विधीयते अश्रद्धया अश्रद्धया उतं दत्तम् तपस्तप्तम् तपस्तप्तम् कृतं च यत् कृतं च यत् असदित्युच्यते असदित्युच्यते पार्थ पार्थ न च तत्प्रेत्य न च प्रेत्य न च तत्प्रेत्य न च तत्प्रेत्य नो इह नो इह ओम तत्सदिति ओम तत्सदिति श्रीमद्भगवद्गीतासु श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रीकृष्णार्जुन संवादे श्रद्धात्रय श्रद्धात्रय विभागयोगो विभागयोगो नाम सप्तदशोध्यायः प्रिय वीक्षकरे ತುಂಬಾ ಚೆನ್ನಾಗಿ ಕಲಿಸಿದರಲ್ವಾ ವಾಣಿ ಮಹೇಶ್ವರೇ ನಿಮಗೆ ಧನ್ಯವಾದಗಳು ಯಾರ್ಯಾರು ನೀವು ನನ್ನ ಚಾನೆಲ್ಗೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗಿಲ್ಲ ದಯವಿಟ್ಟು ಚಾನಲ್ಗೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗಿ ಹಾಗೆ ನಿಮ್ಮ ಫ್ರೆಂಡ್ಸ್ಗೆ ಫ್ಯಾಮಿಲಿ ಮೆಂಬರ್ಸ್ಗೆ ನಿಮ್ಮ ರಿಲೇಟಿವ್ಸ್ಗೂ ನನ್ನ ಚಾನಲ್ ಲಿಂಕ್ನ ಶೇರ್ ಮಾಡಿ ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗಿ ಅಂತ ತಿಳಿಸ್ಕೊಡಿ ಥ್ಯಾಂಕ್ ಯು